गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम्
समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
वुद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ वुद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ वुद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ वुद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ वुद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ वुद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ
उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सगुंसुजेथामयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुंसेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्ज्ञप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः।